श्री गायत्री अष्टकम्। विश्वामित्र तपः फलां प्रियतरां विप्रालिसंसेवितां नित्य विवेकदां स्मितमुखीं खण्डेन्दुभूषोज्ज्वलां ताम्बूलारुणभासमानवदनां मार्ताण्डमध्यस्थितां गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननां जातिपङ्कजकेतकी कुवलयैः सम्पूजिताङ्घ्रिद्वयां तत्त्वार्थात्मिकवर्णपङ्क्तिसहितां तत्त्वार्थबुद्धिप्रदां प्राणायामपरायणैर्बुधजनैः संसेव्यमानां शिवां गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननां मञ्जीरध्वनिभिः समस्तजगतां मञ्जुत्वसंवर्धनीं विप्रप्रेङ्कितवारिवारित महारक्षो गणां मृण्मयीं जप्तुः पापहरां जपासुमनिभां हंसेन संशोभितां गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननां काञ्चीचेलविभूषितां शिवमयीं मालार्धमालाधिकान् बिभ्राणां परमेश्वरीं शरणदां मोहान्धबुद्धिच्चिदां भूरादित्रिपुरां त्रिलोकजननीं मध्यात्मा शाखानुतां गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननां ध्यातुर्गर्भकृशानुतापहरणां सामात्मिकां सामगां सायङ्कालसुसेवितां स्वरमयीं दूर्वादलश्यामलां मातुर्दास्यविलोचनैकमतिमत्त खेटीन्द्रसम्राजितां गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननां सन्ध्यारागविचित्रवस्त्रविलसद् द्विप्रोत्तमैः सेवितां ताराहारसुमालिकां सुविलसद् रत्नेन्दुकुम्भान्तरां राकाचन्द्रमुखीं रमापतिनुतां शङ्खादिभास्वत्करां गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननां वेणीभूषितमालकध्वनिकरैर्भृङ्गैः सदा शोभितां तत्त्वज्ञानरसायनघ्नरसना सौधभ्रमद्भ्रामरीं नासालङ्कृतमौक्तिकेन्दुकिरणैः सायन्तमश्छेदिनीं गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननां पादाज्जान्तररेणुकुङ्कुमलसत् फालद्युरामावृतां रम्भानाट्यविलोकनैकरसिकां वेदान्तबुद्धिप्रदां वीणा वेणुमृदङ्गकाहलरवान् देवैः कृतां शृण्वतीं गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननां हत्यापानसुवर्णतस्करमः गुर्वङ्गनासङ्गमान् दोषान् शैलसमान् पुरन्दरसमाः सञ्छिद्य सूर्योपमाः गायत्रीं श्रुतिमातुरेकमनसा सन्ध्यासूये भूसुरा जप्त्वा यान्ति परां गतिं मनुमिमं देव्याः परं वैदिका इति श्रीमच्छङ्कराचार्यविरचितं श्रीगायत्र्याष्टकम्।